इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधि तिवारी। आदौ मुख्यवार्ताः। अद्य प्रधानमन्त्री नरेन्द्र मोदी परीक्षा पे चर्चा इत्यस्य कार्यक्रमस्य माध्यमेन विद्यालयीय छात्रैः, शिक्षकैः, अभिभावकैश्च सह वार्ता विहिता। कथितं च यत् प्रतियोगिताः अपि च सम्भावितसमस्याः जीवने प्रेरणादायकाः भवन्ति, परञ्च प्रतिस्पर्धा स्वस्था भवेत्। प्रवर्तननिदेशालयः भूमिविनिमय वित्तावसर प्रवञ्चनायां राष्ट्रिय जनतादलस्य प्रमुखेन लालू प्रसादेन परिपृच्छां विहितवान्। पूर्वोत्तरीय जॉर्डन देशे अमेरिकीय आवासे ईरान समर्थितानां समूहानां ड्रोन इत्याख्ये आक्रमणे 3 अमेरिकीय सैनिकाः व्यापादिताः, 34 च सैनिकाः व्रणिताः जाताः। अपि च FIH इति पुरुषाणां विश्वचषक हॉकी प्रतिस्पर्धायां ओमानदेशस्य मस्कट नगरे भारतेन अद्य जमैकादलं पूल बी इत्याख्यां 13-0 इति अंकैः पराजितम्। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणा नरेन्द्र मोदिना अभिव्यक्तं यत् प्रतियोगिताः अपि च सम्भावि समस्याः जीवने प्रेरणादायकाः भवन्ति, परञ्च एतादृशी प्रतिस्पर्धा स्वस्था भवेत्। असौ छात्रैः कथितवान् यत् प्रतिस्पर्धा स्वात्मना भवेत्, न तु परात्मना। नवदिल्ल्याम् अद्य अस्य वर्षस्य परीक्षा पे चर्चा इत्यस्य कार्यक्रमस्य माध्यमेन विद्यालयीय छात्रैः, शिक्षकैः, अभिभावकैश्च सह वार्तावधौ प्रधानमन्त्री प्रावोचत् यत् यदि जीवने समस्याः नैव भवतु तावत् जीवनं प्रेरणारहितं, मनोबलरहितं च भवति। श्रीमोदिना अग्रे कथितं यत् केचन अभिभावकाः स्वीय परिचयप्रपत्रस्य यथा स्वकीयस्य बालस्य अङ्कपत्रस्य उपमितिं कुर्वन्ति। अयं व्यवहारः अनुचितो वर्तते। प्रधानमन्त्री अवोचत् यत् चिन्तायुताः बालाः प्रतिकूलपरिस्थितिरहिताः भवेयुः, यतोहि मानसिकपीडनं जीवनस्य अङ्गीभूतं भवति। विद्यार्थिनां मानसिकपीडा दूरीकरणे शिक्षकाणां भूमिका महत्वपूर्णा भवति। असौ अग्रे अवदत् यत् विद्यार्थी अध्यापकयोः मध्ये सम्बन्धः पाठ्यक्रम-पाठ्यवृत्ति इत्युभाभ्यां दूरे भूयात्। प्रधानमन्त्रिणा निगदितं यत् विद्यार्थिनां समस्यानां निवारणम् अभिभावकैः, शिक्षकैश्च करणीयम्। प्रधानमन्त्री विद्यार्थिभ्यः समुचित स्वास्थ्याय अकथयत् यत् एतदर्थं तुलित आहारः, व्यायामश्च आवश्यकौ स्तः, यतोहि स्वस्थ मस्तिष्काय स्वस्थ शरीरस्य आवश्यकता वर्तते। अस्मिन् क्रमे पर्याप्त निद्रा अपि अत्यावश्यकी वर्तते। श्री नरेन्द्र मोदिना चर्चितवान् यत् विद्यार्थिनः निर्णयकुशलाः भवेयुः। यदा भ्रमस्थितिः जायते तावत् समाधानार्थं चर्चा आवश्यकी। चर्चया सह समस्यातः अग्रेसरणमपि आवश्यकं भवति। भावी परीक्षां निध्याय प्रधानमन्त्री समुदीरितवान् यत् छात्राः अत्यधिकं प्रश्नानाम् उत्तराणां लेखनाभ्यासं कुर्वन्तु। यदि अभ्यासो भवति तर्हि परीक्षाकेन्द्रेषु छात्राः चिन्ताकुलाः नैव भविष्यन्ति। केन्द्रीय शिक्षामन्त्री धर्मेन्द्र प्रधानः भाषितवान् यत् राष्ट्रं युवप्रतिभानां नेतृत्वे एकं विकसित राष्ट्रं भविष्यति। अनेन समुदीरित यत् परीक्षा पे चर्चा इति कार्यक्रमः जनक्रान्तित्वेन जातः। प्रवर्तननिदेशालयस्य दलमेकं बिहारराज्ये भूमिविनिमय वृत्त्यवसर प्रवञ्चनायां राष्ट्रिय जनतादलस्य प्रमुखेन लालू प्रसाद यादवेन परिपृच्छां विहितवान्। लालू प्रसादः तस्य च पुत्री मीसा भारती अद्य पटनानगरस्य प्रवर्तननिदेशालयस्य कार्यालयं गतवन्तौ। बृहत्तमायां संख्यायां RJD इत्यस्य दलस्य समर्थकाः प्रवर्तननिदेशालयस्य कार्यालयात् बहिः उपस्थिताः आसन्। इदं प्रथमवारमस्ति यदा केन्द्रीयाभिकरणेन पटनानगरे अस्मिन् प्रकरणे श्री प्रसादाय समाह्वानं सम्प्रेषितम्। केन्द्रीय अन्वेषणाभिकरणेन भूमेः विनिमये वृत्त्यवसरः इत्यस्मिन् प्रकरणे आरोपपत्रमेकं समाविष्टम्। प्रवर्तननिदेशालयः अस्य आरोपपत्रस्य आधारे धनशोधनप्रकरणस्य निरीक्षणं विदधाति।
ध्यातव्यमस्ति यत् इयं प्रवञ्चना 4अधिक-2000तमवर्षतः 9अधिक-2000 वर्षं यावत् तस्मिन् समये समत्पुन्ना जाता। अस्मिन् अवधौ लालू प्रसाद यादवः संयुक्त प्रगतिशील गठबन्धनस्य प्रशासने रेलमन्त्री आसीत्। लालू प्रसादः तस्य च पारिवारिक सदस्याः अपि अस्मिन् प्रकरणे आरोपिणः सन्ति। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूस् ऑन AIR इति चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। संयुक्त सैन्याभ्यासः सदा तनसीग् इति भारत सऊदी अरब देशयोः मध्ये राजस्थान प्रदेशे समारब्धः। रक्षामन्त्रालयेन उक्तं यत् 45 सैन्यकर्मीयुतस्य सऊदी अरब दलस्य प्रतिनिधित्वं रॉयल सऊदी लैंड फोर्सेस् इत्येषः करोति। भारतस्य 45 सैन्यकर्मीयुतस्य दलस्य प्रतिनिधित्वं ब्रिगेड ऑफ द गार्ड्स इत्येतस्य एका वाहिनी कुर्वन्ती अस्ति। अभ्यासोऽयम् अग्रिममासस्य 10 दिनाङ्कपर्यन्तं प्रचलिष्यति। रक्षामन्त्रालयः उक्तवान् यत् अस्य अभ्यासस्य उद्देश्यम् अर्धमरुप्रदेशे संयुक्त सैन्याभ्यासाय द्वयोः पक्षयोः सैनिकानां प्रशिक्षणं वर्तते। पूर्वोत्तरीय जॉर्डन देशे अमेरिकीय आवासे इरान समर्थितानां समूहानां ड्रोन इत्याख्ये आक्रमणे 3 अमेरिकीय सैनिकाः व्यापादिताः, 34 सैनिकाश्च व्रणिताः जाताः। इदं प्रथमवारमस्ति यदा इस्राएल देशे विगतवर्षे अक्टोबर मासस्य 7 दिनाङ्के हमासस्य आक्रमणानन्तरम् अस्मिन् स्थले जाते आक्रमणे अमेरिकी देशीयाः सैनिकाः मारिताः। सैनिकानाम् आवासीयक्षेत्रेषु ड्रोन यन्त्रेण आक्रमणं जातं, येन बृहत्तमायां संख्यायां सैनिकाः व्रणिताः जाताः। राष्ट्रपतिः जो बाइडेनः अत्रावसरे अस्य आक्रमणस्य दोषी अन्वेषणस्य वचनबद्धतां प्रकटितवान्। अमेरिकादेशस्य आधिकारिकसूत्रेण समुदीरितं यत् प्रहारोऽयं गतरात्रौ सीरियादेशस्य सीमास्थिते टावर 22 इत्याख्ये एकस्मिन् लघु सीमदुर्गे सञ्जातः। शिक्षामन्त्रिणा स्पष्टीकृतं यत् उच्चशिक्षणसंस्थानेषु एकं पदमपि अनारक्षितवर्गे नैव करिष्यति, यत् समाजस्य वञ्चितवर्गेभ्यः संवैधानिकरीत्या संरक्षितम् अस्ति। नवदिल्ल्यां वार्ताहरान् सूचयन् केन्द्रीय शिक्षामन्त्री धर्मेन्द्र प्रधानः प्रत्यपादयत् यत् केन्द्रीय शैक्षणिक संस्थान अधिनियमः 19-2000 इत्यस्य क्रियान्वयनस्य अनन्तरम् आरक्षणविषये अस्पष्टतायाः अवसरो नैव वर्तते। प्रवर्तन निदेशालयस्य दलमेकं झारखण्डस्य मुख्यमन्त्रिणः हेमन्त सोरेनस्य नवदिल्ल्याः आवासं सम्प्राप्तवान्। दलं तेन सह सेनायाः भूमेः अवैध क्रय-विक्रयाभ्यां सम्बद्धे धनशोधनप्रकरणे पृच्छां करिष्यति। निदेशालयेन पूर्वमेव अस्मिन् प्रसङ्गे अस्य मासस्य 20 तारिकायां श्री सोरेन इत्यनेन सह रांचीस्थिते तस्य आवासे अपि परीक्षा कृता। ऊर्जापूर्ति समस्याग्रस्तेन जापानदेशस्य चन्द्रावतरकेण सप्ताहानन्तरं प्रचालनं पुनः समारब्धम्। चन्द्रावरोहणतः समारब्धस्य 9-दिवसीयस्य आशङ्कानन्तरं जापान आन्तरिक अन्वेषणाभिकरणेन साफल्येन मून स्लिंग इत्येतस्य अन्वेषणाय स्मार्ट अवरोहकेण सह सम्पर्कः स्थापितः। FIH इति पुरुषाणां विश्वचषक हॉकी प्रतिस्पर्धायां ओमानदेशस्य मस्कट नगरे भारतेन अद्य जमैकादलं 13-0 इति अङ्कैः पराजितम्। अनेन विजयेन सह भारतीयदलं प्रतिस्पर्धायाः प्रागुपान्त्यचक्रे प्रविष्टम्। इयं प्रतियोगिता श्वः क्रीडिष्यते इति वार्ताः।